वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जे रामकृष्णः इति तिरुपतिराष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्ययप्रकरणम् अवीभावप्रकरणञ्च समाश्रित्य यत् दशमं पत्रं प्रवर्तते तत्र अवीभावसमासप्रकरणे यावदवधारणे इत्यारभ्य नवसूत्री विचारः इत्यंशे पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा आदौ प्रस्तावना, ततः उपोद्घातः, तदनन्तरं नवानां सूत्राणाम् अत्र पाठः प्रचलिष्यति। यथा यावदवधारणे सुप्रतिना मात्रार्थे अक्षशलाकासंख्याः परिणा विभाषा लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया यस्य चायामः तिष्ठद्गु प्रभृतीनि च पारे मध्ये षष्ठ्या वा इत्येवं नवानां सूत्राणाम् अर्थविचारः अत्र प्रचलिष्यति। अन्ते पाठस्य सारः प्रतिपादयिष्यते। अतीते पाठे यथा सादृश्ये इति सूत्रस्य लघुव्याख्यानं, यथा हरिस्तथा हरः इति तत्सूत्रस्य उदाहरणं, यद्विशेषवान् हरिः तद्विशेषवान् हरः इति बोधः इति स्थूलतः व्याख्यानं, ततः भाष्यानुसारिणस्तु इति नागेशस्य स्वीयः सिद्धान्तस्तत्र प्रदर्शितः। सूत्रोदाहरणं भवति यथाशक्ति यथाबलम् इत्यादि। पूर्वसूत्रेण यथार्थत्वेन तु नात्र समासः शक्यः, सूत्रगृहीताव्ययेन तेन न समासः इति सिद्धान्तात्। प्रकृतसूत्रे यथा सादृशी इति सूत्रे यथा इति शब्दः अव्युत्पन्नः, न तु प्रकारवचने थाल् इति सूत्रविहितथाल् प्रत्ययान्तः। ततः विध्यर्थमेव इदं सूत्रम् इत्यपि तत्र निरूपितं। प्रधानाप्रधानयोः प्रधाने कार्यसम्प्रतिन्यायस्य नात्र प्रवृत्तिः इति च तत्र विस्तृतया उक्तम्। एवमाद्याः विषयाः अतीते पाठे अधीताः। सम्प्रति अस्मिन् पाठे पूर्वोक्तया रीत्या यावदवधारणे सुप्रतिना मात्रार्थे अक्षशलाकासंख्याः परिणा विभाषा लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समय यस्य चायामः तिष्ठद्गु प्रभृतीनि च पारे मध्ये षष्ठ्या वा इति नवानां सूत्राणाम् अर्थविचारः क्रियते इति पुनरपि एतेषां सूत्राणां विवरणम् अस्माभिः दत्तं। तत्र आदौ यावदवधारणे इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे अष्टमं सूत्रमिदं यावदवधारणे इति। यावत् अवधारणे इति पदविभागः द्विपदं सूत्रमिदम्। अत्र समर्थः पदविधिः इति परिभाषा प्रवर्तते। प्राक् कडारात् समासः इति सूत्रम् अधिक्रियते। सः सुपा इति सूत्रम् अधिक्रियते। सुबामन्त्रते पराङ्गवत्सरे इति सूत्रात् सुपा इति पदम् अनुवर्तते। अव्ययीभावः इति सूत्रञ्च अधिक्रियते। तथा च अवधारणबोधकं यावत् इति सुबन्तेन समस्यते इति सूत्रार्थः। उदाहरणं यावत् श्लोकं, यावन्तः श्लोकाः तावन्तः अच्युतप्रणामाः इति लौकिकः विग्रहः। यावत् जस् श्लोक जस् इति स्थिते प्रकृतसूत्रेण अर्थात् यावदवधारणे इति सूत्रेण अवीभावसमासः, कुर्तद्धितसमासाश्च इति सूत्रेण समुदायस्य प्रातिपदिकत्वं, तेन सुपो धातुप्रातिपदिकसूत्रेण सुपः लुक् भवति। ततः यावत् श्लोकम् इत्यत्र तकारः शकारः यः श्रूयते षष्ठोटि इति सूत्रेण शकारस्य स्थाने छकारादेशः। ततः स्तोश्चुनाश्चुः इति सूत्रेण यावति इत्यत्र तकारस्य स्थाने श्चुत्वेन चकारः यावत् श्लोक इति जातं। ततः समुदायात् सोजसमोट् इत्यादि प्रथमभक्ते एकवचने सुप्रत्यये अव्ययादाप्सुपैः सूत्रेण तस्य लुकि प्राप्ते नावीभावदतोऽन्तपञ्चम्य इति सूत्रेण सुस्थाने अम् आदेशः पूर्वरूपं च प्रवर्तते।
तथा च अत्र यावत् श्लोकम् इति रूपं सिद्ध्यति। एवं यावदमत्रं ब्राह्मणान् आमन्त्रयस्व इति। नाम यावन्ति अमत्राणि पञ्च षड्वा तावतः ब्राह्मणान् आमन्त्रयस्व इत्यत्र यावदमत्रम् इत्यपि तत्र उदाहरणं भवति। अत्र शेखरकाराः संख्यादिना इयत्ता परिच्छेदो अवधारणम्। नाम यावदवधारणम् इति सूत्रे अवधारणपदं श्रूयते। किं नाम अवधारणम् इत्युक्ते प्रकृतसूत्रे संख्यादिना इयत्ता परिच्छेदः अवधारणं तद्बोधकं यावदित्यव्ययं समस्यते इत्यर्थः। अवधारणे किं यावद्दत्तं तावद्भुक्तं कियद्भुक्तमिति नावधारयामि इत्यर्थः। इयत्ता परिच्छेदरूपः अर्थः अत्र नास्ति। यावद्दत्तं तावद्भुक्तं कियद्भुक्तमिति नावधारयामि इत्युक्ते तत्र इयत्ता परिच्छेदरूपस्य अर्थस्य अभावेन नात्र समासः। अनन्तरम् इयत्ता परिच्छेदः इत्युक्तम्। इयतः भावः इयत्ता नाम परिमाणं तत्परिच्छेदः तस्य परिच्छेदः तत् निश्चयः। अव्ययम् इति पदमपि तत्र पूर्वसूत्राद् अनुवर्तते। तेन अनव्ययस्य यावतः व्यावृत्तिः नाम यत् अव्ययं यावत् तेनैव समासः भवत्यत्र। अनव्ययम् इत्युक्ते यावान् यावन्तो यावन्तः इति वर्तते तस्य व्यावृत्तिर्भवति। अनन्तरम् अश्वपदविग्रहः इति पूर्वमुक्तं यावन्तः श्लोकाः तावत् अच्युतप्रणामः इति। अत्र हरदत्तः यावदित्यव्ययं चास्ति तद्धितान्तञ्च विद्यते अतो नित्यसमासेऽपि तद्धितान्तेन विग्रहः इति पदमञ्जर्याम्। अवधारणे इत्युक्त्य यावद्दत्तं तावद्भुक्तम् इत्यत्र अवधारणरूपस्य अर्थस्य अभावेन नात्र समासः। नावधारयामि कियद्भुक्तमिति इयत्ता परिच्छेद अभावात् नात्र समासः। अनन्तरं सुप्रतिना मात्रार्थे इति सूत्रस्य व्याख्यानम्। अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे नवमं सूत्रमिदं सुप्रतिना मात्रार्थे इति। सुप् प्रतिना मात्रार्थे इति पदविभागः त्रिपदं सूत्रमिदम्। अत्रापि प्राग्वत् समर्थः पदः इति परिभाषा प्रवर्तते। अधिक परिभाषा उपतिष्ठते। प्राकडारात् समास इति सूत्रम् अधिक्रियते। सहसुप इति सूत्रम् अधिक्रियते। अविभावः इति च अधिक्रियते। सुबामन्त्रते पराङ्गवस्तर इति सूत्र सुप् इति पदम् अनुवर्तयितुं शक्यते। तथा च सुबामन्त्रते इत्यतैव सुप् ग्रहणे अनुवर्तमाने पुनः सुप् ग्रहणेन पूर्वसूत्रात् नाम अव्ययविभक्ति इत्यादि सूत्रात् अव्ययम् इति पदं नानुवर्तते इति ज्ञाप्यते। अत्र मात्रार्थे इत्युक्तं मात्रा नाम बिन्दुः अथवा अल्पम् इत्यर्थः। तथा च मात्रार्थे वर्तमानेन प्रतिना सुबन्तं समस्यते इत्यर्थः। यथा शाकप्रति शाकस्य लेशः इत्यर्थः। प्रक्रिया तत्र पूर्ववदेव। मात्रार्थे इत्युक्त्य वृक्षं प्रति विद्योतते विद्युत् इत्यत्र न अयं समासः। अत्र कुत्र वृक्षं प्रति विद्योतते विद्युत्र लक्षणे प्रति इत्यस्य लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रेण लक्षणे अर्थे प्रति इत्यस्य कर्मप्रवचने संज्ञा। तेन कर्मप्रवचनिक्ति द्वितीय सूत्रेण द्वितीयाभक्तौ वृक्षं प्रति विद्योतते विद्युत् इति व्यस्तप्रयोग एव भवति। नात्र समासः। कुतः इत्युक्ते मात्रार्थाभावात् इति स्थूलतः व्याख्यानम्। अत्र नागेशोपाध्यायः सुप्रतिना मात्राशब्दः अल्पपर्यायः पुनः सुग्रहणम् अव्यय निवृत्त्यर्थं स्पष्टं वर्तते। अन्यथा यदि अत्र सुग्रहणं न क्रियते चेत् दोषामन्यमः नाम अव्ययपदस्य अनुवृत्तिः स्यात्। दोषा इति अव्ययं रात्रिः इत्यस्मिन् अर्थे दोषामन्यम् अहः इत्यादौ दोषादीनां वृत्तिविषये सत्त्वप्रधानता दर्शनात् तादृशाव्ययेनैव समासः स्यात् न तु पूर्वोक्तरीत्या प्रति इत्यादिना अव्ययेन समासः न भवेत्। अनन्तरं वृक्षं प्रति इति मूलं लक्षणे प्रतिः पूर्वमुक्तं
लक्षणेत्थं भूताख्यान भागवीप्सासु प्रतिव्रणसूत्रेण लक्षणेऽर्थे प्रति इत्यस्य कर्मप्रवचने संज्ञा इति कर्मप्रवचनीयत्वं तु प्रतेः गतिर्गतौ इति निघाता भावाय। अत्र कर्मप्रवचनीयसंज्ञायाः का आवश्यकता इति चेत् गतिर्गतौ नाम तत्र उद्देश्यं किमित्युक्ते प्रतिशब्दयोगे द्वितीया विभक्तिः प्रकारान्तरेण साधयितुं शक्यते उपपदविभक्तिः समया निकषाः प्रतियोगेषु एवं द्वितीया साधयितुं शक्यते। अतः कर्मप्रवचनीयद्वारा अत्र द्वितीया विभक्तेः साधनस्य का आवश्यकता इति चेत् अत्र गतिर्गतौ इति सूत्रेण निघाता भावाय इति। नाम यदा कर्मप्रवचनीयसंज्ञा वर्तते न गतिसंज्ञा न च उपसर्गसंज्ञा इति हेतोः अत्र गतिर्गतौ गतिसंज्ञायाः अभावात् निघातः न प्रवर्तते इत्येतदर्थमत्र इदमुक्तम् इति। अनन्तरं तृतीयं सूत्रम् अक्षशलाकासंख्याः परिणा। द्विपदं सूत्रमिदम् अक्षशलाकासंख्याः परिणा इति पदविभागः। अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे दशमं सूत्रमिदम् अक्षश्च शलाका च संख्या च अक्षशलाका संख्याः इति इतरेतर योगद्वन्द्व समासः। समर्थः पदीति परिभाषा उपतिष्ठते सुबामन्त्रते पराङ्गवसरसोत्सुप् इति पदम् अनुवर्तते प्राकडारात् सहसुपा अवीभावः इति त्रीणि सूत्राणि अधिक्रियन्ते। तथा च अक्षशलाका संख्याः नाम अक्षशब्दः शलाकाशब्दः संख्यावाचकस्य शब्दः परिणा समस्यन्ते इत्यर्थः। यथा अक्षेण विपरीतं वृत्तम् इत्यस्मिन् अर्थे अक्षपरि अत्र अक्ष ङस् परि इति अलौकिकविग्रहवाक्यं। तदानीम् अनेन सूत्रेण अवीभावसमासः प्रातिसंज्ञा सुबुलुग् भवति। एवम् अक्षपरि पूर्वोक्तया रीत्या विशिष्टा सुप्रते अवीभावसंज्ञायाम् अव्यादावसूत्रेण सुबुलुग् भवति अक्षपरि इति भवति। एवं शलाका परि एकपरि इति। एवं स्थिते अत्र वचनं वर्तते इदं सूत्रं कुत्र प्रवर्तते इत्युक्ते कितव्यवहारे इति वक्तव्यम् इति। कितव्यवहारणं यत्र द्यूतव्यवहारः भवति द्यूतक्रीडा भवति तत्रैव इदं सूत्रं प्रवर्तते इति वचनम्। अत्र शेखरकाराः अक्षशला समस्यन्ते इति शेषः। नाम सूत्रं कथं वर्तते अक्षशलाका संख्याः परिणा किं समस्यन्ते इति शेषः। पराजये एव अयं समासः इत्युक्तं मूले। अत्र उच्यते पंचिकानाम द्यूतं पंचभिः कवर्दैर्भवति। पंचिका इति द्यूतं पंचभिः कवर्दैः तद्यूतं भवति। तत्र यदि सर्वे अक्षाः उत्तानाः अवाञ्चो वा भवन्ति तदा तान् अक्षान् यः पातयति सः जयति। अन्यथा नाम सर्वे अक्षाः उत्तानाः यदि न पतन्ति अवाञ्चो वा न पतन्ति तर्हि अयं जीयते नाम अस्य पराजयः इत्यर्थः। विपरीतवर्तने नाम के तत्र उत्तानाः अवाञ्चो वा जाताः इत्युक्ते अक्षाः। अतः विपरीतवर्तने कर्तृत्वेन अक्षादेः तृतीया भक्तिर्भवति कर्तरि तृतीया इति। वृत्तौ परेः तदर्थः नाम अक्षपरि शलाकापरि एकपरि इत्यत्र परि इति शब्दः यः श्रूयते तत्र अयमर्थः अक्षाणां विपरीतेन वर्तनम् अत्र जातम् इति। अक्ष ङस् परि इत्यलौकिकविग्रहवाक्यम् इति प्रागुक्तम्। नित्यसमासत्वात् अस्वपदविग्रहः वैपरीत्यञ्च जयापेक्षया इति। वैपरीत्यं नाम विपरीतं वर्तते। वैपरीत्यम् इत्युक्ते जयापेक्षया यत्र विजयः प्राप्तव्यः तत्र न प्राप्तः तदेव वैपरीत्यम् इति। अक्षेणेति अत्र अक्षेण विपरीतं वृत्तम् इति कौमुदी। अक्षाभ्यां विपरीतं वृत्तम् अक्षैः विपरीतं वृत्तम् इति द्विवचनान्तेन अथवा बहुवचनान्तेन वा न समासः अनभिधानात्। अक्षत्वेन एकाक्षबोधे एव अस्य साधुत्वं न तु तेन रूपेण अनेकाक्षबोधे। एकत्वादिना बोधस्तु
वृत्तौ नास्त्येव इति भाष्ये स्पष्टम् इति शेखरकाराणां पङ्क्तयः। सम्प्रति नागेशोपाध्यायशास्यः सूत्रे पदद्वयं श्रूयते अक्षशलाकासङ्ख्याः परिणायति समस्यन्ति इति शेषः भवति चेत् सूत्रादेव अर्थः लभ्यते। पराजये एव अयम् इति मूलम्। अत्र विवरणं पञ्चिकानामद्यूतं पञ्चभिः अक्षैः शलाकाभिर्वा भवति। सर्वे उत्तानाः अवाञ्चो वा एकरूपाः अक्षाः यत्र पतन्ति तदानीं पातयति सः तदानीं सः जयति तदभावे पराजीयते। तत्र अक्षादेः कर्तृत्वेन तृतीय वृत्तौ परि विपरीतवर्तनम् इत्यर्थः। लौकिके विग्रहवाक्ये क्रियाश्रवणात् तृतीया भक्त्यन्तं पदम् इति। नाम अत्र अक्षैः पञ्चभिः अक्षैः पञ्चाभिः शलाकाभिर्वा क्रीडति इत्यर्थः। अतः समासे तदभावात् नाम लौकिके विग्रहवाक्ये तु क्रियापदं श्रूयते तेन तत्र कर्तरि तृतीया भक्तिर्भवति। समासे तु क्रियापद अश्रवणात् तत्र न षष्ठी अक्ष ङस् परि इति षष्ठी एव तत्र भवति। नित्यसमासः एकवचनान्त एव अयं समासः नान्यथा अत्र वार्तिकं प्रागुक्तरीत्या उक्तम् इति। अनन्तरं विभाषा इति सूत्रस्य व्याख्यानम् अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे एकादशं सूत्रमिदं भवति। विभाषा अपपरिबहरञ्चवः पञ्चम्या इति सूत्रम्। ततः विभाषा इति योगविभागः क्रियते। अयमेव अस्मिन् सूत्रे विशेषः। वस्तुतः विभाषाधिकारः इति वर्तते किन्तु महाविभाषाधिकारः इत्यप्यस्य नाम। किन्तु विभाषा इति वस्तुतः सूत्रं नास्ति। सूत्रं वर्तते विभाषा अपपरिभरञ्जवः पञ्चम्या इति। तत्र विभाषा इति योगविभागं कृत्वा तस्य अधिकारत्वम् उच्यते इति। कथमित्युक्ते स्वस्थले वाक्यार्थबोधजनने सति स्वानन्तरवर्तिषु वाक्यार्थबोधजनकत्वम् इति। अत्र नागेशोपाध्यायः विभाषा यद्यपि एकार्थी भावे समासस्य व्यपेक्षायां वाक्यस्य च सिद्धेः इदं व्यर्थम्। नाम अस्य सूत्रस्य आवश्यकता नास्ति एव। यतोहि किम् अनेन सूत्रेण चिते विभाषणं विकल्पः। कः विकल्पः इत्युक्ते समासविकल्पः। सत्यं यदा वाक्यं भवति तदानीं विग्रहो भवति, वाक्यं यदा न भवति समासो भवति। एतदर्थं सूत्रम् अनावश्यकम्। एकार्थी भावे एव समासंज्ञादिविकल्पस्तु नेष्यते। तथा न भोः एकार्थी भावस्य वैकल्पिकत्वसिद्ध्यर्थमिदम् इति तु न। एवं समासनिषेधसूत्राणि नाम न निर्धारणे इत्यादीनि सूत्राणि सन्ति तेषामपि व्यर्थतैव। एवं नित्यं क्रीडाजीविकयोः इत्यादिषु सूत्रेषु अथ इति सूत्रे नित्यम् इत्यपि व्यर्थमेव। निषेधविषये कुत्र न निर्धारणे इत्यादिषु एकार्थी भाव अभावेन समास अप्राप्तेः तेषां सूत्राणां वैयर्थ्यम्। नित्याधिकार विषये अस्य अभावेन वाक्यस्य अप्राप्तेश्च। एतावत् सर्वैरपि प्रकारैः विभाषा इत्यधिकारः व्यर्थ एव। तथापि लक्षणैकचक्षुष्कान् मन्दान् प्रति क्व एकार्थी भावो नित्यः क्व पाक्षिकः क्व नास्त्येव इति अवबोधनार्थं सर्वम् आवश्यकं ध्वनितञ्चेदं समर्थसूत्रे भाष्ये इति। वस्तुतः भवदुक्तं सत्यं सूत्रस्य आवश्यकता नास्ति किन्तु ये लक्षणैकचक्षुष्काः भवन्ति अस्मादृशाः मन्दाः तान् उद्दिश्य इदं सूत्रं प्रणीतम्। कुत्र एकार्थी भावः नित्यः भवति कुत्र वा पाक्षिकः कुत्र नास्ति इति अवबोधनार्थं सूत्रमिदम् आवश्यकमित्यंशः समर्थानामिति सूत्रे भाष्ये ध्वनितः। एकार्थी भावः व्यपेक्षा इति वृत्तिर्द्विधा। समासे एकार्थी भावः वाक्ये व्यपेक्षा इति प्रसिद्धमिदम्। अतः अधिकारस्य आवश्यकता नास्ति। समास तत्पुरुषादि संज्ञानां विकल्पस्तु न इष्टः। कुतः निषेधे एकार्थी भावाभावेन निर्धारणे इत्यादीन् व्यर्थान् एव।
किञ्च पूर्वमिदमुक्तमेव नाम वस्तुतः शेखरकाराणां पङ्क्तिभ्यः अर्थः सुष्ठु विज्ञायते एव अथापि किञ्चिदपि इतोपि बोधनार्थम् अयं प्रयासः नित्यं क्रीडाजीवकयोः इति सूत्रे नित्यग्रहणं व्यर्थमेव नित्यत्वे विभाषा अप्रसङ्गात् तत्र भाष्ये किमः नित्यग्रहणेन अभिसम्बध्यते कुत्र नित्यं क्रीडाजीविकयोः इति भाष्ये इयं शङ्का कृता किमः नित्यग्रहणेन अभिसम्बध्यते विधिः आहोस्तित् प्रतिषेधः इति शङ्का समाधानोक्तं विधिरित्याह कुत एतत् विधिर्हि विभाषा नित्यः प्रतिषेधः इत्युक्तम् किञ्च प्रयोजनाभावात् अयं यद्यपि व्यर्थः किन्तु लक्षणेकचक्षुष्कान् मन्दान् प्रति इदं सूत्रम् इति समर्थसूत्रे भाष्ये ध्वनितम् इति अत एव समर्थानां भाष्ये समर्थानां प्रथमाद्वा तत्र द्वौ पक्षौ अत्र स्वभावतश्च एतद्भवति वाक्यञ्च वृत्तिश्च इति स्वभावतः एव भवति इति हेतोः अस्य सूत्रस्य आवश्यकता नास्ति इति सूत्रस्य अनावश्यकता विषये प्रदर्शितम् अत्र शेखरकाराः ते वदन्ति नाम लक्षणैकचक्षुष्कानां दृष्ट्या तत्सूत्रम् आवश्यकं लक्षैकचक्षुष्कं प्रति समर्थ इति सूत्रे तत् प्रत्याख्यातं नाम वैयाकरणाः द्विविधाः भवन्ति कथं लक्षणैकचक्षुष्काः लक्षैकचक्षुष्काः इति नाम सूत्रमेव आश्रित्य ये शब्दानां प्रक्रियां वदन्तः भवन्ति ते सर्वेपि लक्षणैकचक्षुष्काः अस्मादृशाः लक्षैकचक्षुष्काः इत्युक्ते प्रायेण मुनित्रयस्यैव अयं व्यवहारः भवति लक्षैकचक्षुष्काः इति तेषां दृष्ट्या तु समर्थः पदवीसूत्रे भाष्ये इदं सूत्रं प्रत्याख्यातं विभाषा इति सूत्रं प्रत्याख्यातम् एवञ्च विशेषणीभूतेन एकार्थीभावस्य विकल्पादिबोधकानि इमानि सूत्राणि अत एव पारे मध्ये षष्ठ्या वा इति सूत्रे एकया वृत्तिर्विभाषा परया वृत्तिविषये नित्योपवादः इत्युक्तं वृत्तिः एकार्थी भावः समर्थः पदविधिः इति सूत्रे भाष्ये अयं विभाषाधिकारः प्रत्याख्यातः तद्यथा जावर्ते श्रूयतां नाम विभाषाधिकारस्य प्रत्याख्यानं कुत्र वर्तते इत्युक्ते समर्थपदी सूत्रे भाष्ये वर्तते तत्र प्रसंगात् भाष्य पंक्तीनाम् उद्धारणम् अत्र क्रियते वावचनम् अनर्थकं न वावचन नाम विभाषाधिकारः अनर्थकः इति किं कारणं स्वभाव सिद्धत्वात् द्वौ पक्षौ वृत्तिपक्षस्य अवृत्तिपक्षश्चेति स्वभावतश्चेतद्भवति वाक्यञ्च समासस्य तत्र स्वाभाविके वृत्तिविषये नित्ये समासे प्राप्ते वावचनेन किम् अन्यच्छक्यम् अभिसम्बन्धुम् अन्यतः संज्ञायाः न च संज्ञायाः भावाभावौ इष्येते तस्मान्नार्थो वावचनेन तस्मात् नाम एतस्मात् कारणात् वावचनेन इत्युक्ते विभाषाधिकरणेन नार्थः प्रयोजन नास्ति अर्थशब्दः प्रयोजनवाची विशेषणीभूतस्य एकार्थी भावस्य विकल्पादिबोधकानि इमानि सूत्राणि सन्ति नाम द्वितीयाश्रिता द्वितीया सूत्राणि पारे मध्ये षष्ठ्या वा इति सूत्रस्थं भाष्यमत्र प्रमाणम् इति अत्र प्रसङ्गात् तद्भाष्यमपि तत्र प्रस्तूयते तत्र कुत्र पारे मध्ये षष्ठ्या वा इति सूत्रे वावचनं किमर्थं विभाषा समासो यथा स्यात् भोः विभाषाधिकारः वर्तते किल अतः पारे मध्ये षष्ठ्या तावतालं वा इति किमर्थमिति चेत् विभाषा समासो यथा स्यात् समासे मुक्ते वाक्यमपि यथा स्यात् इति समाधानोक्तं नैतदस्ति प्रयोजनं प्रकृता महाविभाषा तया वाक्यमपि भविष्यति इति पुनः शङ्का कृता तदानीम् अत उत्तरं पठति इह पुनर्वावचने क्रियमाणे एकया वृत्तिर्विभाषा अपरया वृत्तिविषये नित्योपवादः इत्येवं रीत्या तत्र पारे मध्ये षष्ठ्या वा इति सूत्रे वाग्ग्रहणस्य सार्थक्यं प्रदर्शितम् अत्र उद्योतकारः नागेशः महाविभाषा विशेषणीभूतेन एकार्थी भावसामर्थ्येनैव सम्बध्यते इति ज्ञाप्यते इति अत्र शेखरकाराः एतत् सामर्थ्यादिति अत्र एतत् करणात्
ಪ್ರಾಕ್ ತದಸಂಬಂಧೇನ ತದ್ವಿಷಯೇ ಏಕಾರ್ಥೀ ಭಾವಸ್ಯ ನಿತ್ಯತ್ವಂ ಇತಿ ಭಾವಃ. ನನ್ವೇವಂ ಸುಪ್ಸುಪಾ ಇತ್ಯಸ್ಯಾಪಿ ನಿತ್ಯತಾಪತ್ತಿಃ. ಏವಂಚ ಭಾಷ್ಯೆ ಸುಪ್ಸುಪಾ ಇತ್ಯುದಾಹರಣಭೂತೆ ವಿಸ್ಪಷ್ಟಪಟುಃ ಇತ್ಯತ್ರ ವಿಸ್ಪಷ್ಟಂ ಪಟುಃ इति विग्रह प्रदर्शन असंगतिः अतः सुप्सुपा इति तु न विभाषा इति. एतत् समासानुवादेनैव अवीभावादि संज्ञा विधानेन सिद्धे पुनः तैस्तैः समास संज्ञा विधानं तदनित्यत्व ज्ञापकम् इत्येवं रीत्या नागेशोपाध्यायस्य पङ्क्तयः सन्ति. आशयः स्पष्ट एव. अत्र शेखरकाराः उपपदमतिं कर्तृकरणे कृता बहुलम आख्यातमाख्यातेन क्रियासातत्ये इत्यादौ उद्देश्य अप्रसिद्ध्या अनेकमन्यपदार्थे इत्यादौ त्र्यादिपद घटित समासरूपोद्देश्य प्रसिद्ध्या तेषु समास संज्ञा विधानस्य आवश्यकत्वेन अर्थाधिकार अनुरोधात् सर्वत्र तस्य विधेयता समर्पकत्वं प्रथमानिर्दिष्टमिति सूत्रे समासे इत्यस्य समासत्वव्याप्य संज्ञा विधायके लक्षणया अव्ययीभावादीनाम् उपसर्जनत्वं साधयितुं शक्यम् इति न तदर्थं समास संज्ञा विधानं चरितार्थमिति भावः. विग्रह प्रदर्शन परोक्त भाष्यादपि तस्य अनित्यत्वं बोध्यम् इति. तदनन्तरं लक्षणेनाभिप्रति आभिमुख्ये इति सूत्रस्य आदौ लघुव्याख्यानम्. अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे चतुर्दशं सूत्रमिदं लक्षणेनाभिप्रति आभिमुख्ये इति. लक्षणेन अभिप्रति आभिमुख्ये त्रिपदं सूत्रमिदम्. अभिश्च प्रतिश्च इति द्वन्द्वः अभिप्रति इति. आभिमुख्ये इत्यत्र अभिमुखमेव आभुख्यमिति स्वार्थे शै. अत्र प्राग्वत् समर्थपरिभाषा उपतिष्ठते. सुभामन्त्रते पराङ्गसरस्वभिति पदमनुवर्तते. प्राकडारा समासः सहसुपा विभाव इति त्रीणि सूत्राणि अधिक्रियन्ते. लक्षणं नाम चिह्नं. चिह्नं वचलक्षणम् इति कोशः. आभिमुख्यद्योतकौ अभिप्रति नाम यौ द्वौ अभिप्रति इति द्वौ आभिमुख्य द्योतकौ तौ द्वौ चिह्नवाचिन विकल्पेन समस्येते. यथा अभ्यग्नि शलभाः पतन्ति प्रत्यग्नि शलभाः पतन्ति इति. समासाभावे वैकल्पिकत्वात् अग्निम् अभि अग्निं प्रति. अत्र अग्निम् अभि इत्यत्र अभिरभागे एवं प्रति इत्यत्र लक्षणे तम भूताख्यन्ति सूत्राभ्याम अभिप्रत्योः कर्म प्रवचने संज्ञा तेन कर्म प्रवचनिक्ति द्वितीया इति सूत्रेण द्वितीया भक्तिर्भवति कदा समासाभाव पक्षे. अत्र शेखरकाराः अभिप्रति आभिमुख्यस्य अग्नेः ज्ञापकत्व संबंधेन अन्वयस्य च द्योतकौ नाम अर्थद्वयस्य द्योतकौ इमौ अभिप्रति. कथम् आभिमुख्य रूपम अर्थम बोधयतः एवं अग्नेः ज्ञापकत्व संबंधेन अन्वयोप्यत्र बोध्यते द्योत्यते. अग्निज्ञाप्यं शलभकर्तृकं पतनम् इति बोधः उदाहरणे भवति. कुत्र अभ्यग्निशलभाः पतन्ति प्रत्यग्निशलभाः पतन्ति इत्यत्र. तथा बोधे च अग्न्यभिमुखत्वं शलभपतनस्य लोक प्रसिद्ध्या मनसा गृह्यते. मानसो बोधो जायते इति आभिमुख्य द्योतकता अभिशब्दस्य न तु वाचकता इत्यर्थः. अग्निज्ञाप्यं शलभकर्तृकं प्रत्यासत्य अग्न्यभिमुखं पतनम् इति बोधः इति अन्ये. कर्म प्रवचनीय द्योत्य संबंधेन अन्वयात् वाक्ये द्वितीया तदाह अग्निम अभि. लक्षणेन इति किम्? लक्षणेन अभिप्रति आभिमुख्ये इति सूत्रम्. लक्षणेन इति पदस्य अभावे को दोषः इति चेत् सृग्घनं प्रति गतः यद्यपि प्रतीति वर्तते किन्तु लक्षणे अर्थे सः नास्ति. सृघ्नात् आगतः तमेव प्रतिनिवृत्तः इत्यर्थः. सृघ्नं प्रति गतः इत्युक्ते यः सृघ्नात् आगतः
तमेव प्रतिनिवृत्तः इति। एतावत् अत्र लक्षणरूपः अर्थः नास्ति इति हेतोः न समासः। आभिमुख्ये किं वृक्षं प्रतिविद्योतते विद्युत् इत्यादौ आभिमुख्यद्योतनाभावे समासो मा भूत्। पूर्वमागतं वृक्षं प्रति विद्योतते विद्युत्, अत्र लक्षणमित्यर्थः वर्तते, आभिमुख्यरूपः अर्थः नास्ति इति हेतोः नानेन समासः। अस्य समासस्य वैकल्पिकत्वेन पक्षे नाम अभ्यग्नि शलभाः पतन्ति, प्रत्यग्नि शलभाः पतन्ति। समास पक्षे, समास अभाव पक्षे तु पूर्वोक्तया रीत्या कर्मप्रवचने संज्ञा भवति, तेन द्वितीया विभक्तिः। अनन्तरम् अभिप्रति इति किं सूत्रं कथं वर्तते? लक्षणेनाभिप्रति आभिमुख्ये इति। आदौ लक्षणेन इति दलस्य सार्थक्यं प्रदर्शितम्, अनन्तरम् आभिमुख्ये किम् इति विशेषणस्य सार्थक्यं प्रदर्शितं। सम्प्रति अभिप्रति इति किम् इति चेत् अग्नेः सम्मुखं शलभाः पतन्ति सम् इति वर्तते। अग्नेः सम्मुखं शलभाः पतन्ति इत्यर्थे सामुख्यरूपः अर्थः वर्तते। कथं? सम्मुखशब्देन प्रति इति, किन्तु अत्र प्रति अथवा अभि इति नास्ति इति हेतोः नात्र समासः। पुनरपि अभिप्रति इति किम्? अग्नेः सम्मुखं शलभाः पतन्ति इत्यर्थे सामुख्यार्थकसंशब्देन लक्षणत्वसम्बन्धेन अन्वये समासो मा भूत्। अत्र अग्नेः सम्मुखं शलभाः पतन्ति इत्यत्र लक्षणे अर्थे तत्र वर्तते, यद्यपि सम्मिति आभिमुख्यार्थकः स्यात्, अस्मिन् अर्थे नास्ति इति हेतोः अभिप्रति इति द्वौ न स्तः इति हेतोः नात्र समासः। तदनन्तरम् अनुर्यत् समय इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे पञ्चदशं सूत्रमिदम् अनुर्यत् समय इति। अनुः यत् समय त्रिपदं सूत्रमिदं। प्रागुक्तरीत्या समर्थपरिभाषा उपदिष्टते, प्राकडारः समासः इत्यधिकरीते, शुभामन्त्रतीत्यतः शुभित्यनवर्तते, सः शुभ इत्यधिकारः अवीभावः इत्यधिकारश्च भवति। लक्षणेनाभिप्रत्याभिमुख्ये इति सूत्रात् लक्षणे इति पदम् अनुवर्तते। अनन्तरं समय नाम किम् इत्युक्ते समया निकषा हिरुक् इत्यमरः, तेन सामीप्यम् इत्यर्थः। इदानीं सूत्रार्थः। यत् नाम सूत्रे यत् इति पदं वर्तते, यं पदार्थं समयाद्योत्यते तेन लक्षणभूतेन अनुना समस्यते, सः अव्ययी भावः। यं पदार्थं नाम यस्य पदार्थस्य इत्यर्थः। अभितः परितः समया निकषाः प्रतियोगे इत्यनेन तत्र द्वितीया विभक्तिर्भवति समया शब्दयोगे। उदाहरणम् अनुवनम् अशनिर्गतः वनस्य समीपं गतः इति। अनु इति शब्दः वर्तते, अस्य अनेन प्रकृतसूत्रेण अत्र समासः कृतः, सामीप्ये अर्थे वनस्य समीपं गतः। अशनिः नाम वज्रम्, अनुवनम् अशनिर्गतः, अशनि नाम वज्रम्। कथं? ह्रादने वज्रमस्त्री स्यात् कुलिशं भिदुरं पविः शतकोटिस्वरुशम्भोदम्भोरिरसनिद्वयोः इत्यमरः। अत्र अस्मात् अमरवचनात् अशनि शब्दः वज्रपर्यायः इति ज्ञायते। अत्र शेखरकारः अनुर्य नाम अनुर्यत् समय लक्षणेन इति वर्तते, अनुवर्तते इत्यर्थः। समय इति अधिकरणशक्तिप्रधानं नाम सामीप्ये इति अधिकरणशक्तिप्रधानं। यदिति सामान्ये नपुंसकं द्वितीयान्तम्। अनुः यत् समय, यत् नपुंसकलिङ्गे वर्तते, द्वितीयाभक्त्यन्तं पदं नपुंसकलिङ्गे कथम् इत्युक्ते सामान्ये नपुंसकम्। यं पदार्थं समय इत्यर्थद्योतकः अनुः नाम यस्य पदार्थस्य सामीप्यवाचकः अनुः तेन अनुना लक्षणभूतेन तद्वाचकेन समस्यते इत्यर्थः। तदाह यमिति। वनादेः लक्षणत्वं समीपद्वारा सामीप्ये वर्तते, स्वसामीप्येन हि वनेन अशनिदेशः ज्ञाप्यते। लक्षणत्वं तु वस्तुसत् निमित्तं न तु तेन सम्बन्धेन अन्वयः, तदाह वनस्य समीपं गतः इति। अनन्तरं यस्य च आयामः इति सूत्रस्य लघुव्याख्यानं। यस्य च आयामः
अष्टाध्यायं द्वितीयाध्यायस्य प्रथमे पादे षोडशं सूत्रमिदं त्रिपदं सूत्रमिदं प्राग्वत् समर्थपरिभाषा उपतिष्ठते प्राकडार समास इत्यधिक्रियते सुबामन्त्रिते पराङ्गस्य सुबित्यन वर्तते सह सुपा अव्ययभावः इत्यर्थः लक्षणेन आभिप्रति आभिमुख्ये इति सूत्र लक्षणे पदम् अनुवर्तते अनुर्यस्सम इति सूत्रात् अनुहित पदम् अनुवर्तते अस्मिन् सूत्रे आयामः इति वर्तते आयामः नाम दैर्घ्यम् इत्यर्थः दैर्घ्यमायाम आनाहः इत्यमरकोशः दैर्घ्यम् आयामः आनाहः इति पर्यायः यस्य दैर्घ्यं नाम सूत्रे वर्तते आयामः इति तस्य अर्थः दीक्षितमहाशयैः प्रदर्शितः दैर्घ्यं यस्य दैर्घ्यम् अनुना द्योत्यते तेन लक्षणभूतेन अनुः समस्यते यथा अनुगंगं वाराणसी अत्र पश्यन्तु अनु इति वर्तते अनुगंगं वाराणसी समासाभावेन मनु इत्यस्य अत्र अनुगंग समासो जातः उपसर्जन संज्ञा पूर्णिपाते च अनुगंगम समासाभावे गंगायाः अनु नाम षष्ठी तत्पुरुष तत्र भवति नाम कोऽर्थ अनुगंगम इत्युक्ते आयामः इत्यस्मिन् अर्थे इदं जातं गंगा दैर्घ्य सदृश दैर्घ्योपलक्षिता वाराणसी नाम गंगा नदी यावद्दीर्घतया वर्तते तावद्दीर्घतया उपलक्षिता वाराणसी नगरी नाम तावद्दीर्घतया इयं नगरी वर्तते इति अत्र प्रसंगात् वाराणसी इति शब्दस्य व्युत्पत्तिः वरञ्च अनश्च वरानः अत्र अनः नाम अनः अनसि अनांसि सान्तं क्लीबे अनः इत्युक्ते जलम् इत्यर्थः अनः क्लीबे जले शोके मातृस्यन्दनयोर्द्वयोः इति कोशः एतत् कोशानुसारेण अनः इति शब्दः क्लीबे वर्तते सान्तः शब्दः जलमित्यर्थः एतावत् वरञ्च अनश्च नाम श्रेष्ठं जलम् इत्यर्थः वरानसः अदूरभव नाम श्रेष्ठं जलं यद्वर्तते तस्य श्रेष्ठस्य जलस्य समीपे या नगरी वर्तते अदूरभव अदूरभवश्च इति सूत्रेण अणुप्रत्ययः तथा च वरानस् अ वारानस् आदिऊर्ध्वौ वारानस् अ अनन्तरम् अण्णन् तत्त्वात् ङीप् क्रियते वाराणसी पूर्वपदात् संज्ञायामकः इति सूत्रेण णत्वमत्र क्रियते अत्र शेखरकारः यस्य दैर्घ्यम् इति नाम यस्य दीर्घ्यं कोऽर्थः यद्दैर्घ्यसदृशदैर्घ्यम् इत्यर्थः यद्दैर्घ्यसदृश गङ्गादैर्घ्यसदृशदैर्घ्यं कुत्र वर्तते वाराणस्याम् अत्रापि लक्षणत्वं वस्तुसदेव निमित्तं तद्ध्वनयन्नाह गङ्गायाः अनु इति तद्योत्य संबंधेन अन्वया भावात् न द्वितीया उपलक्षिता इति पूर्वमुक्तं दैर्घ्योपलक्षिता इति विशिष्टा इत्यर्थः दैर्घ्य सदृश दैर्घ्य विशिष्टत्वम् अनोः अर्थः प्रकृते अनुगंग वाराणसी इत्यत्र अनु इत्यस्य कोऽर्थः इत्युक्ते दैर्घ्य सदृश दैर्घ्य विशिष्टत्वम् अनुशब्दस्य अर्थः तथा बोधे च गंगायाः ज्ञापकत्वस्य वनस्य समीपं गतः इति बोधे च वने ज्ञापकत्वस्य नियमेन मनसा बोधात् अन्यलभ्यत्वेन नात्र तत् मानसो बोधो जायते अनोः द्योत्यत्वम् इति तात्पर्यम् तेन संबन्धेन अन्वयेतु वनम् अनु गंगाम् अनु इति द्वितीयैव इति बोध्यम् इति निवेश्य गंगामनुतां महानदीम् इति रामायणे प्रयोगः वर्तते गंगाम् अनु इति वाराणस्याः स्वरूपेण ज्ञातत्वेपि आयामवैशिष्ट्यज्ञाप्यत्वं बोध्यम् इति अत्र अर्थः तदनन्तरं तिष्ठद्गु प्रभृतीनि च इति सूत्रस्य लघुव्याख्यानम् अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे सप्तदशं सूत्रमिदं तिष्ठद्गु प्रभृतीनि च इति पदविभागः तिष्ठद्गु प्रभृति येषां तानि तिष्ठद्गु प्रभृतीनि बहुव्रीहि समासः प्राग्वत् समर्थः पदविधि परिभाषादि एवं सुबामन्त्रिते पराङ्गवत्सरे सुबित्यन वर्तते सह सुबा इति सूत्रम् अधिक्रियते अवीभावः इत्यधिक्रियते एतानि निपात्यन्ते तिष्ठद्गु इत्यादयः शब्दाः निपात्यन्ते तिष्ठद्गुः नाम तिष्ठन्त्यः गावः यस्मिन् काले सः तिष्ठद्गुः इति
अत्र तिष्ठद् गो तिष्ठन्त्यः गमनं तिष्ठति जस् गो जस् तत्र पुंवद्भावः भवति अनन्तरं गोस्त्रियोर्भसंज्ञसूत्रेण हर्षो भवति तिष्ठद्गुः एवमेव आयति गवम् आयत्यः गावः यस्मिन् काले सः कालः इति गवम् अत्र निपात्यन्ते इत्युक्तं निपातनम् अन्यथा प्रयोगे प्राप्ते अन्यथा प्रयोगकरणम् अत्र कथम् अन्यथा प्रयोगः प्राप्तः किमिदेन इदानीं क्रियते इत्युक्ते शत्रादेशः तिष्ठन्त्यः गावः एवम् आयत्यः गावः नाम लटः शत्रादेशः पुंवद्भाव विरहः समासान्तश्च निपात्यन्ते प्रभृति शब्देन खलेयवं खलेबुसं यत्र वस्तुतः तिष्ठद्गु आयितीगवं तावदेव न एवमेव खलेयवं खलेबुसम् इत्यादि भवति इति सूत्रे तिष्ठद्गु प्रभृति निच्चा इति वर्तते अत्र शेखरकारः चेन एषां वृत्त्यन्तरे प्रवेशो न एषां तिष्ठद्गु प्रभृति निचा इति सूत्रानुसारेण ये शब्दाः निपातिताः तेषां वृत्त्यन्तरे प्रवेशो न यथा आतिष्ठद्गु जपेत् सन्ध्यां पश्चिमामायति गवात् इति भट्टिश्लोके तिष्ठद्गु व्यस्तमेव कुतः अत्र पूर्वमुक्तं किमिति चेन एषां वृत्त्यन्तरे प्रवेशो न इति एवमेव तत्र तिष्ठद्गु जपे सन्ध्यां पश्चिमामायति गवात् इत्यत्र तिष्ठद्गु आयति गवमिति भिन्ने पदे इह उक्तोदाहरणद्वये तत्र आद्ये शत्रादेशमात्रं नाम उदाहरणद्वयमुक्तं कौमुद्यां तिष्ठद्गुः आयतिगवम् आद्ये नाम तिष्ठद्गु इत्यत्र शत्रादेशमात्रं निपात्यते किं निपात्यते इत्युक्ते त्रयाणां तत्र कार्याणां निपातनत्वम् उक्तं किन्तु त्रीणि कार्याणि एकत्र न तिष्ठद्गुः इत्यत्र केवलं लटः स्थाने शत्रादेशः निपातितः प्रथमासामानाधिकरण्येऽपि प्रथमासामानाधिकरण्याद् अप्राप्तिः यद्यपि वचन पुरुषः इतिवत् सिद्ध्यति तथापि उपायान्तरमिदम् इति अनन्तरं पुंवद्भावः समासान्तश्च इति पुंवद्भावः उभयत्रापि समानः समास इदम् अन्त्ये समासान्तकार्यं यद् वर्तते तत्तु अन्ते नाम आयिते गौम् इत्यत्र तत्र टच् प्रत्ययः समासान्तः भवति चेन अन्यपदार्थे अव्ययीभावः इति बोध्यं तिष्ठद्गु प्रभृतीनिच्च इति अन्यपदार्थः अतएव तिष्ठन्त्यः गावः यस्मिन् काले आयत्यः गावः यस्मिन् काले इति अन्यपदार्थे अयं बहुव्रीहि समासः अनन्तरं पारे मध्ये षष्ठ्या वा इति सूत्रस्य व्याख्यानम् अष्टाध्यायं द्वितीयाध्यायस्य प्रथमपादे अष्टादशं सूत्रमिदं पारे मध्ये षष्ठ्या वा इति पारे मध्ये षष्ठ्या वा चतुष्पदं सूत्रमिदम् अत्र सहसुभै इत्यादि क्रियते समर्थित परिभाषा वर्तते एवं पारमध्ये शब्दौ षष्ठ्यन्तेन वा समस्येते एदन्तत्वञ्च अनयोर् निपात्यते पारे गङ्गात् मध्ये गङ्गात् नाम पार गङ्गा अत्र पारे गङ्गा अनन्तरम् अव्ययीभावसमासः यदा भवति ह्रस्वः भवति गङ्गा इत्यत्र उपसर्जनसंज्ञाबाधे गोस्त्रे ह्रस्वः भवति पारे गङ्गा विशिष्टात् सुप्रत्यये पारे गङ्गं मध्ये गङ्गम् इति पक्षे तत्पुरुषे गङ्गा पारात् महाविभाषया वाक्यमपि गङ्गायाः पारात् इति एतावत् अत्र त्रीणि रूपाणि भवन्ति कथम् इत्युक्ते पारे गङ्गं मध्ये गङ्गं पारे गङ्गात् मध्ये गङ्गा एवं गङ्गायाः पारात् इति पक्षे षष्ठीति अयं भावः महाविभाषा न एकार्थीभावस्य विकल्पबोधिका पूर्वमुक्तं वृत्तिश्च एकार्थीभावे नित्या इति येन प्राप्तिन्यायेन अव्ययीभावः तत्पुरुषं बाधेत नाम अव्ययीभावसमासः तत्पुरुषं बाधेत कदाचित् येन प्राप्तियोदरारभ्यते इति न्यायेन किन्तु तथा न बाधते यथा एकदेशी समासः तत्पुरुषं बाधेत तद्वद् बाधेत किन्तु तन्न भवति इति कथनार्थं वा इति तल्लाभाय पुनः वाग्ग्रहणम् इति तत्र
आशयः भवति। अनया रीत्या अस्मिन् पाठे एतावता यावदवधारणे सुप्रतिना मात्रार्थे अक्षशलाकासंख्याः परिण विभाषा लक्षणेनाभिप्रत्ययाभिमुख्ये अनुर्यत्समया यस्य चायावः तिष्ठद्गुप्रभृतेन च पारे मध्ये षष्ठ्या वा इति नवानां सूत्राणां विचारः सम्पन्नः इत्येतावता अलमिति शम्।